तुष्टुवागं सुस्तनोभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शतमानं भवति शतायुः पुरुषश्रितेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठते धनं धान्यं पशुं पौत्रलाभं शतसंवत्सरं शतं दीर्घमायुः मनोवाञ्छा प्रसिद्धिरस्तु अस्य यजमानस्य पुत्रस्य पुत्रिकस्य श्री सिद्धि बुद्धि समेत श्री वरसिद्धि विनायक देवता अनुग्रह सिद्धिरस्तु श्री साक्षात् सरस्वती देवता अनुग्रह सिद्धिरस्तु उन्नत विद्या प्राप्तिरस्तु विजयोस्तु शुभं शुभमस्तु पुनरभिगो ब्राह्मणेभ्यः शुभं भवतु सर्व संपदस्तु राइट